ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तद् सकृत् स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य आद्ये प्रकरणे संज्ञाप्रकरणे स्मः। गतपाठे अस्माभिः तत्र प्रत्याहारसूत्राणि आदाय विचारः आरब्धः वर्तते। ततः पूर्वमपि तत्र माहेश्वराणि सूत्राणि इति वा अथवा प्रत्याहारसूत्राणि इति वा अथवा उभयोः समानः अर्थः, तत्र भिन्नभिन्नविदुषां भिन्नभिन्नदृष्टिः या भवति सापि अस्माभिः तत्र चिन्तिता, तद्विषये चिन्तनं कृतं। प्रत्याहारसूत्राणां विषये चर्चा आरब्धा वर्तते। 14 प्रत्याहारसूत्राणि इमानि अस्माभिः प्रकृते दृष्टानि। ततश्च एतावता एतेषां सूत्राणाम् अन्त्याः ये वर्णाः भवन्ति, नाम अन्तिमाः ये वर्णाः भवन्ति, ते वर्णाः इत्संज्ञकाः भवन्ति इति आदौ उक्तवान् ग्रन्थकारः पंक्तौ। येषाम् अन्त्याः इतः, ततः लणसूत्रे कारश्च, नाम लण इति सूत्रे अकारः अपि इत्संज्ञकः वर्तते। हकारादिषु अकारः उच्चारणार्थः इति। तर्हि तत्र व्याख्यात्रा आसां पङ्क्तीनां व्याख्यानं कृतं। केचन विषयाः अस्माकं पुरतः उपस्थापिताः। तत्र इदानीं हकारादिषु, नाम ह य व र इत्यादिषु यः अकारः वर्तते सः उच्चारणार्थः वर्तते। तस्मिन् सन्दर्भे तत्र कश्चन विमर्शः जायमानः वर्तते। ह्यः यः विमर्शः अस्माभिः श्रुतः, तस्मात् अग्रे तस्मिन्नेव सन्दर्भे अत्र ईषद् कथयिष्यते। अर्थात् यत्र ह्यः पङ्क्तिः अस्माभिः अन्तिमा पङ्क्तिः पठिता, ततः अग्रिमा पङ्क्तिः अस्माभिः पठिष्यते। अतः प्रतिदिनं वयं यत्र पाठसमाप्तिं कुर्मः तत्र अङ्कन्या किञ्चिद् चिह्नं स्थापयामः। अग्रिमदिवसे अस्माकं पाठस्मरणाय सौकर्यं यथा स्यात्। तत्र पश्यन्तु, व्याख्यायां मूलपङ्क्तेः आरम्भः स्थूलाक्षरैः कृतः भवति, किञ्चित् आरम्भमात्रमेव। ततः परं तस्य व्याख्यानम् अस्थूलाक्षरैः कृतं भवति। तत्र हकारादिष्वकार उच्चारणार्थ इति तत्र उक्तं खलु। ततः अग्रे व्याख्यात्रा उक्तमासीत्, हकारादीनां सुखोच्चारणार्थं पुनः पुनः अकारपाठः इत्यर्थः। अन्यथा ह य व र इत्येवं क्लिष्टोच्चारणापत्तेः इति भावः, नाम व्यञ्जनानां क्लेशेन उच्चारणं स्यात्। अतः अत्र एषः अकारः हकारादिषु पठितः वर्तते। हकारात् परः, यकारात् परः, रेफात् परः, एवं रीत्या सर्वत्र हल् इति शशसर् हल् इति एतावत् पर्यन्तमपि कथयति। ततः परं तेन उक्तमासीत्, अथवा अचं विना हलाम् उच्चारणाभावात् पुनः पुनः अकारपाठः हकाराद्युच्चारणार्थः इत्येव व्याख्येयम् इति। नाम यदि तादृशी अवधारणा वर्तते, वस्तुतः तादृशी अवधारणा इत्येव न, तत् सत्यमेव अस्ति। नाम स्वरं विना तत्र हलाम् उच्चारणमेव न सम्भवति। स्वरं विना तस्य मुखात् बहिः निस्सरणमेव न भवति हलः अथवा कस्यचित् व्यञ्जनस्य। अतः तथा चेत् प्रकृते पुनः पुनः यः अकारपाठः कृतः वर्तते, सः अकारपाठः अत्र केवल उच्चारणसौकर्यार्थः एव वर्तते इत्येव तत्र वक्तव्यम् इति अस्माभिः गतदिवसे एतावती पङ्क्तिः व्याख्याता, नाम एतावती पङ्क्तिः चिन्तिता। व्याख्यानं तु व्याख्यातुः, अस्माकं तु तत्र चिन्तनं तावदेव। अस्तु,
ततः अग्रे किं कथयति, इतः अस्माभिः अग्रे अद्य पठनीयं वर्तते। अतः एव उच्चैरुदात्तः इति सूत्रे भाष्यं, उच्चैरुदात्तः इति सूत्रं वर्तते, तस्मिन् सूत्रे महाभाष्यकारः पतञ्जलिः इत्थं कथयति। किं कथयति? नान्तरेण अचं व्यञ्जनस्य उच्चारणं भवति। नाम अचम् अन्तरेण, नाम अचं विना, अन्तरेण इत्यस्य कः अर्थः? अचं विना व्यञ्जनस्य उच्चारणं न भवति इति। समीचीनम्। अत्र अग्रे कथयति, अत्र च इदमेव अकारस्य पुनः पुनः उच्चारणं ज्ञापकम् इति। नाम महाभाष्यकारेण यदुक्तं किम्, अन्तरेण अचं, नाम अचं नाम स्वरं विना, अन्तरेण विना तत्र व्यञ्जनस्य उच्चारणं न भवति इति यद् भाष्यकारेण उच्यमानं वर्तते, तत्र किं विनिगमकं, कः नियमः, सूत्रकारेण असौ नियमः कुतः ज्ञापितः इति चेत् कथयति, अत्र इदमेव अकारस्य पुनः पुनः उच्चारणं ज्ञापकं भवति भोः। नाम क्व प्रत्याहारसूत्रेषु हयवर ल हयवर इत्यादिषु तत्र पुनः पुनः यः अकारोच्चारणं यद् अकारोच्चारणं कृतं वर्तते तदेव अस्मिन् विषये ज्ञापकं भवति। कस्मिन् विषये, कस्मिन् सिद्धान्ते ज्ञापकं भवति? नाम अचं विना व्यञ्जनस्य उच्चारणं न सुतरां सम्भवति इति। अग्रे कथयति, एवञ्च वर्णातकारः इति कारप्रत्यये सति ककारः इत्यादि, ककार इत्यादि, तत्र वयं वर्णात् कार इति प्रत्ययं कुर्मः, एवं खलु? तद् अग्रे पठिष्यते अस्माभिः, अग्रिमेषु प्रकरणेषु तद् आगमिष्यति। तत्र वर्णशब्दात्, नाम वर्णं कथयितुं कार इति प्रत्ययं वयं कुर्मः। ककारः, अकारः, लकारः, हकारः, ठकारः, किमपि एवं रीत्या अस्माकं व्यवहारः वर्तते। रकारः, रेफः, रकारः अपि शुद्धः प्रयोगः वर्तते, रेफः अपि शुद्धः प्रयोगः वर्तते। कथं वर्तते? अग्रे स्पष्टीभविष्यति। तत्र वार्तिकद्वयमस्ति, वर्णात्कारः, रादिफः इति। तद् पर्यायेण विकल्पेन प्रवर्तते। सा सर्वापि व्यवस्था अग्रे वक्ष्यते। अत्र कः विचारः अस्ति तत् पश्यन्तु। एवञ्च वर्णात्कारः नाम इति यद् वार्तिकं वर्तते इति, तेन कारप्रत्ययः यः क्रियते, सः कारप्रत्ययः यदा अस्माभिः कस्मात् वर्णात् क्रियते तदा ककारः इति उच्यते। ककारः इति कोऽपि उच्चारणं करोति वा? न खलु। खकारः, टकारः, षकारः, तत्र उच्चारणसौकर्यार्थं व्यञ्जनात् परः अकारः आश्रीयते, अतः ककारः इति वदामः। ककारः इति कोऽपि न वदति, कोऽपि न श्रुतः स्यात् अद्यावधि एतावत्पर्यन्तं बहुद्भिः कथयन्, अथवा क्वापि एवं लिखितमपि न दृष्टं स्यात् यत् स्वररहितः क ततः परे कार, ककार इति श्रवणं कुत्रापि न श्रुतं स्यात्। एवं रीत्या कुत्रापि भवद्भिः न श्रुतं स्यात् अद्यावधि। अतः कथयति, एवं वर्णात्कारः इति कारप्रत्यये सति ककारः, नाम तत्रापि अकारः उच्चारणार्थः स्वीक्रियते। ककारः, खकारः, टकारः, ठकारः इति। वस्तुतः तत्र सः अकारः नास्ति, परन्तु उच्चारणार्थः एव स्वीक्रियते, उच्चारणसौकर्यार्थं। यदि तत्र वर्णद्वयं स्यात् तर्हि तु ककारस्यापि ग्रहणं स्यात्, अकारस्यापि ग्रहणं स्यात्, अकारसहितस्य कवर्णस्य ग्रहणं स्यात्, परन्तु तथा न। वर्णात्, एकस्मादेव वर्णात् कस्माच्चित् तत्र कारप्रत्ययः उक्तः वर्तते। आम्, यत्र तु स्वरः वर्तते तत्र तु स्वरस्यैव ग्रहणं भविष्यति। यथा अकारः, तत्र तु एकः केवलः तत्र विद्यमानः अकारः उच्चारणार्थः न। यदि अकारः इत्यत्रापि अकारः उच्चारणार्थः स्यात् तर्हि अवशिष्टः कः? कार इति अवशिष्टः। कार इति प्रत्ययेन किं प्रयोजनं?
वर्णनिर्देशाय खलु कारप्रत्ययः क्रियमाणः वर्तते। अतः व्यञ्जने एषा चर्चा क्रियमाणा वर्तते। व्यञ्जनात् कारप्रत्ययः यदा क्रियते तत्सन्दर्भे एषा चर्चा क्रियमाणा वर्तते। अतः तत्र कारप्रत्यये सति अपि अकारः उच्चारणार्थः आश्रीयते इत्यर्थः। तच्च ऋषिणा अस्माकं कृते ज्ञापितं वर्तते। हयवर इत्यादिषु तत्र व्यञ्जनानां सौकर्यार्थं सारल्यार्थं स्वरस्य आलम्बनाय, यद्यपि ते स्वराः तत्र न परिगण्यन्ते, परिगणनं तु तत्र व्यञ्जनानामेव अस्ति हयवरट् इत्यतः आरभ्य, सौकर्यदृष्ट्या सः अकारः तत्र तत्र उच्चारितः तावदेव। अग्रे किं कथयति पश्यन्तु। वाक् इत्याद्यवसानेषु यथा वाक् अथवा रामात् कृष्णात् येषां पदानाम् अन्ते हल् वर्णः श्रूयते। तत्र कथयति इत्याद्यवसानेषु, नाम वाक् इत्यादिषु प्रयोगेषु अवसाने नाम अन्ते विद्यन्ते क इत्यादयः ये वर्णाः वाक् इत्यत्र यथा अवसानेषु, वृक्ष इत्यादौ संयुक्तवर्णेषु च, वृक्षा इत्यत्र पश्यन्तु, वृ ततः क ततः ष ततः अ, वृक्ष इत्यत्रापि ककारानन्तरं स्वरः नास्ति। अपि च वाक् इत्यत्रापि ककारानन्तरं स्वरः नास्ति। तर्हि कथयति, तर्हि अत्र अभिप्रायः कः अस्ति, किमर्थम् एतां पङ्क्तिम् आरब्धवान् अस्ति, अर्थात् नाम व्यञ्जनस्य सौकर्यार्थम् उच्चारणं भवतु, ततः स्वरस्य आश्रयणं स्वीक्रियते इति खलु भवता उच्यमानम् अस्ति। अत्र हकारादिषु अतः एव तत्र अकारपाठः यः कृतः वर्तते सः अकारपाठः उच्चारणसौकर्यार्थः वर्तते। तर्हि वाक् इत्यत्रापि कुतः न? अत्रापि उच्चारणार्थः अकारः, उच्चारणसौकर्यार्थम् अकारः कुतः न स्वीक्रियते? वाका इति कुतः न उच्यते? एवं वृक्ष इत्यत्रापि संयोगत्वेन उच्यते खलु, कषयोः संयोगं विधाय तत्र उच्चारणं क्रियते। तत्रापि उच्चारणसौकर्यार्थं ककारात् परः अकारः कुतः न आश्रितः? वृकष इति कुतः न उच्यते इति चेत् तद् कथयति इत्यादौ संयुक्तवर्णेषु च पदान्ते चोः कुः इत्यादि विधिबलात्, पदान्ते चोः कुः इत्यादि विधिबलात् हलोनन्तराः संयोगः इत्यादि शास्त्रबलात् च नायन्नियमः इत्यलम्। एवं खलु। कः अभिप्रायः इति चेत् कथयामि। वाक् इत्यत्र तु चोः कुः इत्यनेन सूत्रेण मूलशब्दः तत्र कः भवति? वाच् इति, चकारान्तः। तस्य चोः कुः इत्यनेन सूत्रेण कुत्वं विधीयते। तर्हि कथयति इति इत्यादि विधिबलात्, विधि नाम इति विधानबलात् चोः कुः इति सूत्रम् अग्रे पठिष्यते। अग्रे कथयति हलोनन्तराः संयोगः इत्यादि शास्त्रबलाच्च, अपि च वृक्ष इत्यादिषु कष अनयोः संयोगसंज्ञा कृता वर्तते। सः तत्र विशिष्टं विधानं वर्तते। नायन्नियमः इत्यलं, तत्र विशेषनियमविधानसामर्थ्यात् व्यञ्जनानाम् उच्चारणार्थं स्वरस्य आलम्बनं स्वीकर्तव्यम् इति यः नियमः सूत्रकारेण ज्ञापितः ध्वनितः, सः नियमः वाक्वृक्ष इत्यादिषु न भवति। कुतः? तत्र विशेषविधिसामर्थ्यात् अस्य स्वरोच्चारण नाम उच्चारणसौकर्यार्थं स्वरालम्बनपरकस्य नियमस्य बाधः भवति। अवगम्यते वा? सरलतया कथयामि यदि, नाम हकारादिषु अकारः उच्चारणार्थः यथा तद्वत् सर्वत्र स्वीक्रियतां, वाक् वृक्ष इत्यादिषु अपि। न तथा न, तथा चेत् अव्यवस्था भविष्यति। वाक् इत्यस्य स्थाने वाका इति वदिष्यन्ति, तत्तु अशुद्धं, तथा तु लोके न श्रूयते। एवं वृक्ष इति कषयोः संयोगः न भविष्यति, वृकष इति स्यात्, अनिष्टता स्यात्। परन्तु तथा न, तत्र
अग्रे अस्य नियमस्य अपवादनियमाः सन्ति। नाम अपवादनियमः अथवा विशेषविधानबलात्। वाक् इत्यत्र कुत्वं विहितं, विशेषेण तत्र तस्य कवर्गादेशः कृतः वर्तते, चकारस्य क इति विधानं कृतं वर्तते चोः इत्यत्र। तत्र अज्भिः अव्यवहिताः हलः संयोगसंज्ञाः भवन्ति, तत्र वर्णानां संयोगः भवति इति पठिष्यते अस्मिन्नेव संज्ञाप्रकरणे अस्माभिः। अतः संयोगसंज्ञायाः विधानसामर्थ्यात् यदि अत्र अकारः मध्ये स्थापितः तर्हि संयोगः एव कथं स्यात्? उच्चारणगतः संयोगः अपि न स्यात्, लेखनगतः संयोगः अपि न स्यात्। अतः यत्र तु व्यञ्जनानि आदाय विशिष्टः विधिः क्वचित् अग्रे उक्तः वर्तते सूत्रकारेण, तत्र अयं नियमः न प्रवर्तते इत्यर्थः। तदेव उक्तवान् नायं नियमः इत्यलम् इति विचारस्य, नाम एतं विचारम् अत्रैव उपसंहरति इत्यलम् इति। कं विचारं? हकारादिषु अकारः उच्चारणार्थः इति एतं विचारं भवतु। इदानीम् अत्र अग्रे विशिष्टः कश्चन विचारः आरभ्यमाणः वर्तते ग्रन्थकारेण। तत्र अतीव सरलरीत्या टीकाकारः अपि अस्मान् प्रवेशयन् अस्ति। तत्र एषः विचारः, यद्यपि सर्वेपि विचाराः अथवा यत्किमपि शास्त्रं भवतु नाम, सम्यक्तया बुद्धौ श्रुत्वा तत्रापि बकध्यानपूर्वकं तस्य बुद्धौ प्रवेशं कृत्वा कदाचित् केषुचित् सिद्धान्तेषु पुनः पुनः चिन्तनस्य अपेक्षा भवति। अपि च शास्त्रं तदधीनताम् एव लभते। शास्त्रस्य अधीनता, अस्माकम् अधीनता, अस्मदधीनता नाम शास्त्रे अस्माकं गतिः। वस्तुतः वयं शास्त्रस्य अधीने स्यामः, न तु शास्त्रम् अस्मदधीनं। यतः शास्त्रस्य श्रेष्ठत्वं वर्तते। अतः भवतु। एवं तर्हि तत्र तत्तत् शास्त्रस्य केचन सिद्धान्तपराः तादृशाः विचाराः वर्तन्ते, कदाचित् तेषां ध्यानेन श्रवणेन अपि, सकृतश्रवणेन अवगमनं तु भवति, परन्तु पुनः पुनः चिन्तनेन एव ते विचाराः बुद्धौ दृढतया तिष्ठन्ति। अपि च यथा मया पूर्वमपि उक्तम्, अधुनापि उच्यमानं वर्तते, संज्ञाप्रकरणम् इदम्, अपि च इतः अग्रिमं प्रकरणं यद्वर्तते परिभाषाप्रकरणम् इत्येतत् प्रकरणद्वयं तत्र समग्रस्य अपि नव्यव्याकरणस्य वा अथवा पाणिनीयव्याकरणस्य आधारभूतं वर्तते, बेस् अस्ति। अत्र प्रकरणद्वये अपि अधिकानि सूत्राणि प्रायशः अष्टाध्याय्याः प्रथमाध्यायस्य प्रथमपादादेव स्वीकृतानि वर्तन्ते प्रायशः। ततः बहिर्भूतानि अपि सन्ति, ततः बहिर्भूतानि न सन्ति इति न, परन्तु प्रथमपादस्य अपि वर्तन्ते एव। अतः तत्र यथा अष्टाध्यायीक्रमेण प्रथमस्य पादस्य अवगमनं विना समग्रायाः अष्टाध्याय्याः अवगमनं दुष्करं भवति, तद्वत् प्रकृते नव्यक्रमे अपि संज्ञाप्रकरणं परिभाषाप्रकरणं च सुष्ठु यदि अस्माभिः न ज्ञायेत तर्हि वयं तत्र अग्रिमान् विषयान् ज्ञातुमेव न शक्नुमः। यतः यथा एव वयं परिभाषाप्रकरणतः बहिः निर्गमिष्यामः, नाम अग्रे गमिष्यामः, तत्क्षणमेव अत्र पठितानां सिद्धान्तानां तत्र एप्लिकेशन् भविष्यति, नाम तत्र तेषां विनियोगः भविष्यति। अतः एकैको अंशः अत्र सिद्धान्तपरः अपि दार्ढ्येन यत्नेन अस्माभिः अवगन्तव्यः। इदं प्रकरणद्वयं यस्य अवगतं, येन बुद्धौ धृतं, तस्य नास्ति अग्रे व्याकरणशास्त्रे, व्याकरणे, सिद्धान्तजगति किमपि अवगन्तुं दुष्करं। समीचीनम्, अस्तु। अपि च विषयः एकः अन्यः अपि कः वक्तव्यः चेत् पुनः पुनः मध्ये मध्ये स्मारयन् भविष्यामि, गतेषु पाठेषु अपि स्मारितं वर्तते। अष्टाध्यायीं पुरस्कृत्य एव कौमुदीं पठेम।
अष्टाध्यायीसूत्रक्रमः अस्माकं बुद्धौ भवतु। यदि तु भवतां सविधे समयः अस्ति तर्हि अवश्यम् अष्टाध्याय्याः पारायणं प्रतिदिनं कुर्वन्तु। करणं कुर्वन्ति यदि तत्तु अत्युत्तमं वर्तते। अत्युत्तमं नाम अतीव उत्तमं वर्तते। यदि कण्ठस्थीकरणं न सम्भवति तर्हि प्रतिदिनं यदि अष्टाध्याय्याः पारायणम् अस्माभिः क्रियते तर्हि तद् अतीव क्षेमाय भवति, अतीव लाभाय भवति, अत्र सारल्याय च भवति कौमुद्याः अवगमनाय। किञ्च तावदपि यदि न शक्यते तर्हि यत्समये वयं यत् सूत्रं पठन्तः स्मः तत्सूत्रम् अष्टाध्याय्यां क्व, ततः प्राक्तनानि सूत्राणि कानि, किं प्रकरणम् अष्टाध्याय्यां प्रचलति, ततः अग्रे च कानि सूत्राणि वर्तन्ते, तेषाम् अपि अस्माकं ज्ञानं भवेत्। तद्वयं तत्तत्समये स्मारयन्तः भवामः। अभिप्रायः संक्षेपतः एषः। यथा भवन्तः कौमुदीं पुस्तकमादाय पठन्तः सन्ति तथैव भवद्भिः पार्श्वे अष्टाध्यायीपुस्तकम् अपि स्थापनीयं यदि पूर्णतया बोधः अपेक्षितः तर्हि। समीचीनं। किञ्च एकः विषयः अत्र इतोपि वक्तव्यः। शास्त्रं त्वरितया बुद्ध्या अनुक्षणम् एव अन्तः प्रविशेत् इति न भवति, कस्यापि न भवति। सापेक्षत्वं शास्त्रस्य भवति। कानिचन वर्षाणि दातव्यानि भवन्ति, कदाचित् तु कानिचन जीवनानि दातव्यानि भवन्ति, कदाचित् कानिचन जन्मानि दातव्यानि भवन्ति। तपसः इदं कार्यम् इति कृत्वा, परन्तु यः श्रद्धया तपसा च प्रवर्तते, श्रद्धावान् सन् प्रवर्तते, निश्चयेन तस्य कृते अमीषां सिद्धान्तानां प्राप्तिः भवत्येव, तत्र नास्ति संशयः। भवतु नाम इदानीम् अधिकं न वदन् अग्रिमं विचारं प्रति इदानीं गच्छन् अस्मि। वयं च सर्वेपि मिलित्वा अग्रिमं विचारं करिष्यामः। सद्यः इदानीम् अग्रिमविचारस्य आरम्भात् पूर्वं सद्यः करिष्यमाणविचारस्य पृष्ठभूमिविषये किञ्चित् वदामि। पठनसमये अस्माकं सम्भ्रमः यथा न स्यात् तदर्थम्। इदानीं प्रकृते अग्रे हलन्त्यम् अपि च आदिरन्त्येन सहेता इति सूत्रद्वयं यद्वर्तते, तत्र हलन्त्यम् इति प्रथमाध्यायस्य तृतीयपादस्य सूत्रम्, आदिरन्त्येन सहेता इति प्रथमाध्यायस्य प्रथमपादस्य एव सूत्रं भवति। एतत् सूत्रद्वयमादाय अग्रे चर्चा प्रचलिष्यति। तत्रापि चर्चा का नाम, अनयोः उभयोः सूत्रयोः मिथः परस्परम् अन्योन्याश्रयः वर्तते। अन्योन्याश्रयश्च कश्चन दोषः भवति। अन्योन्याश्रयः कथं वर्तते इति तु वयं ज्ञास्यामः, परन्तु प्रकृते अन्योन्याश्रयविषये एव किञ्चित्, नाम अन्योन्याश्रयत्वं नाम किं, तद्विषये एव किञ्चित् अस्माभिः अत्र चर्चा क्रियते। मिथः अन्यतरस्य आश्रयः अन्योन्याश्रयः वर्तते। यत्र अन्योन्याश्रयः शास्त्रे उपतिष्ठते, क्वचित् लोकेपि, तत्र कार्यं न सम्भवति। यथा कश्चन खञ्जः वर्तते, कश्चन च अन्धः वर्तते। खञ्जः अन्धम् उत्थापितवान् अस्ति, नैव, अन्धः खञ्जम् उत्थापितवान् अस्ति। यथा खञ्जः तु चलितुं न शक्नोति, अन्धः चलितुं शक्नोति। खञ्जः चलितुं न शक्नोति, अन्धः द्रष्टुं न शक्नोति। उभाभ्यां मार्गं प्रति गन्तव्यं वर्तते। अतः तत्र खञ्जः यदि नेत्रेण दृष्ट्वा मार्गं न सूचयेत्, नाम एवं गच्छतु, अस्यां दिशि एवम् अग्रे एवं रीत्या पादन्यसनं करोतु, तावत्पर्यन्तम् अन्धः चलितुं न शक्नुयात्। यदि अन्धः न चलेत्, यदि अन्धः तत्र चलनं नारभेत, तर्हि खञ्जस्य अग्रे गमनं न स्यात्। यदा खञ्जेनापि अग्रे गन्तव्यं वर्तते, अन्धेनापि अग्रे गन्तव्यं वर्तते, मिथः आश्रयः वर्तते। तर्हि लोके तु कश्चन उपायः आश्रियते। अस्तु, अहम् आदौ भवतः कृते मार्गं सूचयामि, भवान् चलतु, इतः एवमेवं गच्छामः। अतः सः अन्योन्याश्रयः
परिहृतः वर्तते। यदि तत्र मिथः प्रतीक्षायां कश्चन भवति, आम् सः आदौ वदेत्, मार्गं सूचयेत्, तदा अहं चलिष्यामि, अथवा सः आदौ चलेत्, ततः अहं मार्गं दर्शयिष्यामि इति यदि तत्र विवादः स्यात्, नाम मिथः आश्रयः यदि स्यात्, मिथः आश्रये सति कश्चन तत्र आरम्भं यदि न कुर्यात् अग्रे गन्तुं, तर्हि तत्र अन्योन्याश्रयदोषवशात् अग्रे गमनमेव न स्यात्। तद्वद् एव अत्रापि तादृशी एव काचित् स्थितिः आदिरन्त्येन सहेता इति सूत्रे, अपि च हलन्त्यम् इति सूत्रे जाता वर्तते, जायते। सा स्थितिः, तादृशी परिस्थितिः अत्र युक्त्या ग्रन्थकारेण परिह्रियते। अस्तु, तर्हि एतादृशः अन्योन्याश्रयः अचिरेण सः कथं सम्भवति तद् अचिरेण अस्माभिः ज्ञास्यते। वयं च व्याख्यानुसारम् अग्रे गच्छामः। व्याख्याता अस्मान् सर्वं बोधयन् अग्रे गमिष्यति। इतः पूर्वं यदि भवतां स्वीये जीवने व्याकरणाध्ययनस्य किञ्चित् वा सञ्चयः वर्तते, तर्हि पठितं हलन्त्यम् इति यत् सूत्रं, तस्य अर्थं भवन्तः स्मर्तुं शक्नुवन्ति, अथवा सामान्येन तेन किं कार्यं क्रियते इति भवन्तः स्मरन्ति चेत् अत्र सौकर्यम्, अत्र लाभाय भवति। एवमेव आदिरन्त्येन सहेता इत्यपि सूत्रं कदाचित् सामान्यदृष्ट्या अपि भवद्भिः चिन्तितं स्यात् यदि, अथवा पठितं स्यात्, तमपि सामान्येन स्मरन्तु। विशेषेण तु अत्र स्मारयिष्यते एव, परन्तु प्राज्ञानं यदि भवतां किञ्चन मनसि वर्तते, तर्हि तं बुद्धौ आनेतुं प्रयासं कुर्वन्तु। ततः अग्रे भवतां पूर्वज्ञानानुसारम् अत्र इतोपि उत्तमतया अवगमनं भविष्यति। यदि सूत्रद्वयस्य विषये सुतराम् एतावता यैः न श्रुतम् अस्ति, न ज्ञातं वर्तते एतावत्पर्यन्तम् अपि, तथापि भवन्तः ध्यानेन यदि श्रोष्यन्ति सर्वम् अपि अवगमनम् अत्र भविष्यति। आम्, अपरः विषयः, पौर्वापर्यं नितान्तम् अपेक्षितम्। आम्, विस्मरणं भवति, सर्वेषां भवति, अङ्गीकुर्मः। महतां विदुषामपि भवति, येषां जीवनमेव अतीतं वर्तते शास्त्रे, तादृशाः ज्ञानवृद्धाः, वयोवृद्धाः, तादृशामपि विस्मरणं भवति, तत्र क्लेशः नास्ति। परन्तु स्मरणद्वारा वा पौर्वापर्यम् अस्माभिः अवगमनपूर्वकम् उपस्थापनीयं यत्र यत्र अपेक्षा वर्तते। नाम पौर्वापर्यं नाम पूर्वं पठितः विषयः, अधुना पठितः च पठ्यमानः च विषयः, तयोः मध्ये अन्तःसम्बन्धविशेषः कश्चन इत्यर्थः। भवतु, किं कथयति अग्रे तत् शृण्वन्तु। ननु चतुर्दशसूत्र्यां, ननु इति पूर्वपक्ष उपस्थापनादिषु भवति, अथवा कस्यचित् पक्षस्य उपस्थापनाय ननु इति अव्ययस्य प्रयोगः क्रियते इति मया पूर्वम् उक्तमपि आसीत्, भवन्तः स्मरन्ति। ननु चतुर्दशसूत्र्यां, चतुर्दशानां सूत्राणां समाहारः चतुर्दशसूत्री अग्रे पठिष्यते। समासप्रकरणे कथम् अस्य पदस्य निर्माणं भवति विस्तरेण पठिष्यते। अस्तु, तस्यां चतुर्दशसूत्र्यां णकाराद्यन्तवर्णानां, नाम णकारादयः सन्ति ये अन्तवर्णाः, नाम अन्तिमे ये वर्णाः सन्ति, अयुण् इत्यत्र ण, ऋलृक् इत्यत्र क, एवङ् इत्यत्र ङ, तेषां वर्णानाम् इत्संज्ञा प्रतिज्ञाता। नाम इत्संज्ञा भवति इति अस्माभिः काचित् प्रतिज्ञा प्राप्ता, नाम कश्चन अवगमः, कश्चन तत्र सिद्धान्तः श्रुतः। कुतः? येषाम् अन्त्या इतः इत्युक्तं खलु, अतः तदेव कथयति। येषाम् अन्त्याः इतः इति तत् कथयति। तद् अनुपपन्नम् इति, नाम तस्य उपपत्तिः न जाता अस्ति एतावता। इदं तु ग्रन्थकर्तुः वचनं, ग्रन्थकर्तुः नाम सिद्धान्तकौमुदीकारस्य इदं वचनं। किम्? इमानि सर्वाणि वचनानि कानि? इति माहेश्वराणि सूत्राणि अणादिसंज्ञार्थानि येषाम् अन्त्याः इतः लणसूत्रे कारश्च हकारादिषु अकारः उच्चारणार्थः इति सर्वम् एतेन उक्तानि सन्ति एतावता।
परन्तु तत्र प्रामाण्यं किं? शास्त्रदृष्ट्या कथं तद् उच्यते? ऋषिप्रमाणं तत्र किम् इति चेत् अतः एव उपपत्तिः न जाता वर्तते। अर्थात् अस्य सिद्धान्तस्य येषाम् अन्त्याः तत्र इतः भवन्ति, अन्तिमवर्णाः इतसंज्ञकाः भवन्ति, इति एतस्य सिद्धान्तस्य एतावता तत्र स्पष्टता न जाता अस्ति, अथवा तत्र नियमपूर्वकं येषाम् उपपत्तिः नाम उत्पत्तिः अथवा निर्मितिः अथवा तत्र सिद्धान्तस्य नियमगत तत्र नियमगतः विषयः नोक्तः जातः वर्तते एतावत् पर्यन्तम् इति कथयित्वा ततः अग्रे कथयति तेषाम् एव वर्णानाम् अय्युण् इत्यत्र ण ऋल् ऋक् इत्यत्र क एवं सर्वम् अन्तं हल इति सूत्रं यावदपि तेषां हि हलन्त्यम् इति सूत्रेण इत्संज्ञा वक्तव्या इति। हलन्त्यम् इत्यस्य सूत्रार्थं वयं जानीमः, न जानीमश्चेदपि सामान्येन अत्र अवगन्तुं शक्नुमः। उपदेशे अन्त्यं हल् इत् स्यात्। तत्र सूत्रकारेण वार्तिककारेण अपि च भाष्यकारेण ये वर्णाः उक्ताः उच्चारिताः सन्ति, यानि वचनानि उच्चारितानि सन्ति, तेषां वचनानाम् अथवा तेषाम् उपदेशभूतानां वचनानाम् अन्त्यवर्णः यः वर्तते, यदि सः अन्त्यवर्णः व्यञ्जनरूपः भवति तर्हि तस्य इत् संज्ञा भवति इति तस्य सूत्रस्य अर्थः। अतः हलन्त्यमिति सूत्रेण इत् संज्ञा वक्तव्या। समीचीनम्। अग्रे कथयति इतः एव एकैकोऽपि विषयः इदानीं ध्यानेन श्रोतव्यः। यतः अन्योन्याश्रयदोषः यः वर्तते, आदौ तु अन्योन्याश्रयः कथम् अनयोः द्वयोः सूत्रयोः जायमानः वर्तते इति अवगन्तव्यं। तर्हि सः दोषः कथं भवति इति अवगन्तव्यं। ततः परं तस्य परिहारः अवगतः भविष्यति। अतः एकैकस्यापि सोपानस्य तत्र आरोहणसमये एव दार्ढ्येन पादः तथा स्थापनीयः, स्खलनं यथा न स्यात्। अस्तु, तच्च सूत्रं किं कथयति? हलन्त्यमिति सूत्रेण इति संज्ञा वक्तव्या। तच्च सूत्रं हल् पदार्थावगमोत्तरमेव प्रवृत्तिमर्हति। एवं खलु? तस्य प्रवृत्तिः कदा स्यात्? अथवा वयं स्मः पाठकाः ये पठन्तः स्मः तत्सूत्रं, तस्य सूत्रस्य प्रवृत्तिः हल् पदार्थावगमोत्तरमेव। हल् पदार्थः नाम हल् नाम कः? हल् इति कश्चन धातुः वा? धातुपाठे हल् इति धातुः अपि पठ्यते। अथवा तत्र हल् इति कश्चन शब्दस्वरूपो वा? अथवा हल् इति किमपि भिन्नमेव सूत्रम् अस्ति वा? अथवा हल् इति कश्चन प्रत्याहारः वर्तते वा? अथवा हल् इति व्यञ्जनानि सन्ति, हयवरट् इत्यतः आरभ्य हल् इति सूत्रस्य लकारं यावत् इति वा इति कथं ज्ञायेत? कथं नाम हल् इति अस्ति कः इति तु एतावता अस्माभिः न ज्ञातं वर्तते खलु। हल् इत्यस्य यदा अर्थः ज्ञातः भविष्यति ततः परमेव हलन्त्यम् इत्यस्य सूत्रस्य प्रवृत्तिः भविष्यति खलु। न सामान्येन अस्माकं बुद्धौ बोधः वर्तते, यतः अस्माभिः तानि सूत्राणि पूर्वं पठितानि स्युः, श्रुतानि स्युः लघुकौमुद्यादिषु, तस्य अर्थः च अवगतः वर्तते। परन्तु प्रकृते इदानीं सिद्धान्तशः विचारः क्रियमाणः वर्तते। चिन्तयन्तु, वयं प्रथमतया क्षन्तव्यः, प्रथमतया इति प्रयोगः न युज्यते। प्रथमतया वयम् इदं पठन्तः स्मः। तत्र सूत्रम्, अतः तत्र हल् पदार्थः कः इत्येव जिज्ञासा जायते। हल् इत्यस्य अर्थः कः? हल् इत्यस्य अर्थः यदा ज्ञातः भविष्यति ततः परम् एव तत्र हलन्त्यम् इत्यस्य सूत्रस्य प्रवृत्तिं कर्तुम् अस्माकं तत्र सामर्थ्यम् आगमिष्यति। क्व तस्य सूत्रस्य प्रयोगः कर्तव्यः इति अस्माभिः विषयः अवगतः भविष्यति खलु। यदि
हल्पदार्थमेव न जानीमः तर्हि कथं हलन्त्यम् इत्यस्य सूत्रस्य प्रवृत्तिः तदेव कथयन् अस्ति। तच्च सूत्रं नाम हलन्त्यम् इति यत् सूत्रं वर्तते हल्पदार्थावगमोत्तरमेव नाम हल्पदार्थस्य अवगमनोत्तरं हल्पदार्थस्य अवगमः नाम अवगमनं यदा भविष्यति ततः परम् एव उत्तरं नाम ततः परम् एव अथवा ततः अनन्तरम् एव तस्य प्रवृत्तिः भवितुम् अर्हति इतसंज्ञाविधायकस्य हलन्त्यम् इति सूत्रस्य। समीचीनं कथयति हल संज्ञा च हल इति सूत्रे नाम हल संज्ञा या वर्तते नाम हल नाम कस् हल नाम किम् अथवा हल इत्यस्य कः अर्थः हल इत्यस्य का हल इति संज्ञा या वर्तते तस्याः स्वरूपं किम् अतः हल संज्ञा च हल इति सूत्रे नाम अयोणृके योज हवरडलणयमगणनं झभञ घढ धर्जगडदश खभः छठ चटदव कपै षषसर् हल इति चतुर्दशं प्रत्याहारसूत्रं यद्वर्तते तद् अत्र विवक्षितम्। हल संज्ञा च हलिति सूत्रे नाम हलिति प्रत्याहारचतुर्दशे सूत्रे लकारस्य इत्संज्ञायां सत्यां नाम तस्य यदा इत्संज्ञा करिष्यते तदा आदिरन्त्येन सहेता इति सूत्रेण वाच्या एवं खलु। हल् इत्यस्मिन् सूत्रे हल् तत्र विद्यमानः यः लकारः वर्तते तस्य इत्संज्ञा यदा भविष्यति किं पश्यन्तु पङ्क्तिम् इत्संज्ञायां सत्यां तस्य इत्संज्ञा यदा भविष्यति केन हलन्त्यम् इति इत्यनेन सूत्रेण तदा इत्संज्ञकं हल इति सूत्रस्य लवर्णं गृहीत्वा आदिरन्त्येन सहेता इति सूत्रं तत्र हयवरट् इत्यस्य हकारादारभ्य हल इति सूत्रस्य लकारं यावत् हल इति प्रत्याहारस्य निर्माणं करिष्यति। समीचीनम्। आदिरन्त्येन सहेता इत्यस्यापि सूत्रस्य सामान्यं ज्ञानं भवतां स्यादेव प्राक्तनसूत्रेषु प्राक्तनग्रन्थेषु पठितत्वात् लघुकौमुद्यादिषु नापि अस्ति तर्हि अपि तत् प्रत्याहारविधायकं सूत्रं भवति। प्रत्याहारसंज्ञा आदिरन्त्येन सहेता इत्यनेन सूत्रेण क्रियते। प्रत्याहारश्च नाम कः? प्रत्याह्रियन्ते आह्रियन्ते संक्षिप्यन्ते वर्णाः येन सः प्रत्याहारः। यथा ऐयुण अत्र आद्यस्य अकारस्य ग्रहणं भवति ग्रहणं कुर्मः अन्त्यस्य अणकारस्य च ग्रहणं कुर्मः लाघवेन अण् इति वदामः। अतः अण् इत्यनेन एव तत्र अ इ उ एतेषां वर्णानां ग्रहणं भवति। अतः अण् इति प्रत्याहारे एते त्रयः वर्णाः भवन्ति इति विषयः भवद्भिः ज्ञायते परन्तु अत्र स्मार्यते मया तावदेव। एवं किल। ततः कथयति हलिति सूत्रे लकारस्य इत् संज्ञा च हलन्त्यम् इति सूत्रेण वाच्या। समीचीनम्। अयमेव अन्योन्याश्रयदोषः जायमानः अस्ति अतः ध्यानेन श्रोतव्यम् एकैकोऽपि विषयः। समीचीनं। हल् प्रत्याहारसिद्धिः भविष्यति आदिरन्त्येन सहेता इत्यनेन सूत्रेण। तत्र तदापि कदा? यदा आदिरन्त्येन सहेता इति सूत्रम् इत् संज्ञकः वर्णः कः अथवा इत् इति कः, इत् नाम कः इति ज्ञातः इति यदा ज्ञास्यति इति यदा इत् पदार्थस्य स्पष्टता आदिरन्त्येन सहेता इति सूत्रस्य भविष्यति। इत् पदार्थज्ञानं यदा भविष्यति ततः परमेव हल् इति प्रत्याहारज्ञानं खलु भविष्यति। ततः अग्रे किं कथितवान् अस्यां पङ्क्तौ? हलिति सूत्रे लकारस्य इत् संज्ञा च हलन्त्यम् इति सूत्रेण वाच्या। तत्र लकारस्य इति संज्ञा हलन्त्यम् इत्यनेन सूत्रेण कथनीया वर्तते। उपदेशान्त्यं हलित् स्यात् इति अर्थं पुरस्कृत्य। समीचीनं। कथयति अग्रे एवञ्च हलिति सूत्रे नाम हलिति प्रत्याहारसूत्रं यद् वर्तते चतुर्दशं तस्मिन् सूत्रे लकारस्य इत् संज्ञायां सत्यां
नाम लकारस्य इत्संज्ञा यदा भवति तदा आदिरन्त्येन सहेता इति हलसंज्ञासिद्धौ हलन्त्यम् इति सूत्रप्रवृत्तिः इति। एवं खलु? नाम हलिति सूत्रे यदा लकारस्य इत्संज्ञा या वर्तते सा इत्संज्ञा यदा सिद्धा भविष्यति अथवा इत्संज्ञायां सत्याम् एव आदिरन्तेन सहेता इति इत्यनेन सूत्रेण हलसंज्ञायाः सिद्धिः करिष्यते खलु? हलसंज्ञासिद्धिः नाम हल इति प्रत्याहारसंज्ञायाः सिद्धिः। एवं खलु? हल इति प्रत्याहारः कश्चन वर्तते, अतः हल इति प्रत्याहारस्य सिद्धिः तेन करिष्यते। परन्तु कदा करिष्यते? यदा हल इति सूत्रे लकारः इत्संज्ञकः वर्तते इति स्पष्टता यदा भविष्यति। कस्य? आदिरन्तेन सहेता इति सूत्रस्य अथवा आदिरन्तेन सहेता इति सूत्रं प्रयुञ्जानः वर्तते यः चिन्तकः अहं भवन्तश्च तस्य इत्यर्थः। समीचीनम्? अतः किं कथितवान्? इत्संज्ञायां सत्यां नाम हल इति सूत्रे लकारस्य इत्संज्ञायां सत्याम् आदिरन्त्येन इति हलसंज्ञासिद्धौ हलन्त्यम् इति सूत्रप्रवृत्तिः। नाम यदा हल् पदार्थः ज्ञातः भविष्यति ततः परमेव खलु हलन्त्यम् इत्यस्य सूत्रस्य प्रवृत्तिः भविष्यति। अग्रे कथयति हलन्त्यम् इति सूत्रेण हल् सूत्रे लकारस्य इत्संज्ञायां हलन्त्यम् इत्यनेन सूत्रेण हल् इति प्रत्याहारसूत्रे लकारस्य इत्संज्ञा करिष्यते। आदिरन्त्येन सहेता इति हलसंज्ञा सिद्धिः। नाम हलन्त्यं पुनः पश्यन्तु, हलन्त्यम् इत्यतः आरभ्य हलन्त्यम् इति सूत्रेण यदा हल् इति सूत्रे लकारस्य इत्संज्ञा करिष्यते ततः परम् एव आदिरन्त्येन सहेता इत्यनेन सूत्रेण हलसंज्ञायाः सिद्धिः करिष्यते। नाम हल् इति प्रत्याहारस्य सिद्धिः करिष्यते। यतः सः इत्पदार्थज्ञानानन्तरं हल् इति सूत्रस्य लवर्णम् इत्संज्ञकं गृहीष्यति। ततः परम् आदि यः वर्णः वर्तते ह इति तं वर्णं गृहीष्यति। ततः परं हल् इति प्रत्याहारसंज्ञायाः सिद्धिं करिष्यति। एवं खलु? कथयति इत्येवं हलन्त्यम् आदिरन्त्येन नाम आदिरन्त्येन सहेता इति समग्रं सूत्रं जानन्तु। हलन्त्यम् आदिरन्त्येन सहेता इत्यनयोः परस्परसापेक्षत्वेन अन्योन्याश्रयत्वात् अबोधः इति। समीचीनम्? एतत् सूत्रद्वयं मिथः आश्रितं वर्तते। एतम् आश्रयम् अहं पुनः कथयामि एकवारं, पुनः ध्यानेन शृण्वन्तु। आदिरन्त्येन सहेता आदिः अन्त्येन सह इता नाम इत्संज्ञकवर्णेन सह यः आदिः वर्तते सः स्वस्य मध्यगानाञ्च मध्ये विद्यमानानां वर्णानामपि ग्राहकं भवति इति खलु कथयति। अत एव अय्युण् इत्यत्र अण इति वदामः चेत् अकारस्यापि ग्रहणं भवति, मध्यगाः सन्ति, मध्ये स्थिताः ये वर्णाः सन्ति इ उ तेषामपि ग्रहणं भवति। समीचीनं? परन्तु आदिरन्तेन सहेता इति यत् सूत्रं वर्तते तत् सूत्रं हल् नाम कः इति कथयिष्यति। नाम हलन्त्यम् इत्यस्मिन् सूत्रे हल् पदार्थः कः इति ज्ञानम् आदिरन्त्येन सहेता इति सूत्राधीनं वर्तते। आदिरन्त्येन सहेता इत्यत्र इत् कः इति ज्ञानं हलन्त्यम् इति सूत्राधीनं वर्तते। समीचीनं? हलन्त्यम् इति वदति तत्र मम कृते बोधयतु अथवा हलन्तस्य पाठकः वयं चिन्तकाः इति मम अभिप्रायः। कथयामि। हलन्त्यम् इति वदति मम कृते आदौ भोः आदिरन्तेन सहेता महोदय मम कृते आदौ इत् इति पदार्थं नैव मम कृते आदौ हल् कः भवति इति बोधयतु, अहं सूचयामि कस्य इत्संज्ञा भवति इति। आदिरन्तेन सहेता इति सूत्रं वदति भोः हलन्त्यम् इति महोदय मम कृते आदौ इत् नाम कः इति बोधयतु, अहम् अनुक्षणम् एव तत्र यः इत्संज्ञकः वर्णः अस्ति तम् इत्संज्ञकं वर्णं गृहीत्वा भवतः कृते हल् इति पदार्थं निर्माय ददामि, स्पष्टतया वदामि यत् हल् कः वर्तते।
न न न न न हलन्त्यं कथयति भोः भवान् आदौ मम कृते हल् सूचयतु हल् कः वर्तते, तदनन्तरम् अहं भवतः कृते कथयामि यत् एते हलः इत्संज्ञकाः भवन्ति। एषः एव मिथः अत्र कश्चन अन्योन्याश्रयः जातः वर्तते। एषः कथयति आद्रन्तेन सहिता कथयति मम कृते इतं बोधयतु अहं भवतः कृते हलं निर्माय ददामि। एषः कथयति हलन्त्यं कथयति मम कृते आदौ हलं बोधयतु अहं भवतः कृते सूचयामि। इत्वर्णाः के वर्तन्ते। अतः एतादृश अन्योन्याश्रये जाते सति अत्र कश्चन अबोधः जायते, विषयः स्पष्टः न भवति, दोषः जायते। यदि अत्र येषाम् अयम् अन्योन्याश्रयदोषः यदि अत्र परिहृतः न स्यात् तर्हि शास्त्रे अग्रे गमनम् एव न भविष्यति। व्याकरणशास्त्रस्य अन्यानि कार्याणि एव अस्माभिः सूत्रान् कर्तुं न शक्यन्ते। कुतः प्रत्याहारसिद्धिः एव न भविष्यति। इतसंज्ञकः न जातश्चेत् कुतः कथं प्रत्याहारसिद्धिः भविष्यति। अन्त्याः इतवर्णाः एव न गृहीताः भविष्यन्ति। अग्रे प्रत्याहारसिद्धेः अभावे प्रत्याहाराः ये तत्र आधारभूताः वर्तन्ते सर्वस्यापि व्याकरणशास्त्रस्य, तस्य सिद्धिरेव यदि न स्यात् तर्हि कथं वा अग्रे शास्त्रस्य तत्र अग्रे वयं ज्ञानं प्राप्स्यामः इति कश्चन दोषः अत्र उत्पन्नः वर्तते। अतः अयम् अन्योन्याश्रयः अयञ्च दोषाय भवति इति अस्माभिः अधुना सम्यक् बुद्धौ स्थापनीयः अस्ति विषयः। अग्रे तस्य परिहाराय युक्तिः कथयिष्यते। कथयति, किं कथयति पश्यन्तु। एवञ्च हल् संज्ञाम् अनुपजीव्य एव हल् सूत्रे लकारस्य केनचित् सूत्रेण इतसंज्ञाम् अबोधयित्वा हलन्त्यम् इति हलाम् इतसंज्ञाबोधनं पाणिनेः अयुक्तम् इत्याशङ्क्य हल् संज्ञाम् अनुपजीव्य एव हल् सूत्रे लकारस्य इत्संज्ञां विधातुं हलन्त्यम् इति सूत्रं द्विः आवृत्य प्रथमं सूत्रम् उपक्षिपति। वदामि पङ्क्तेः समग्रायाः सर्वस्याः अपि पङ्क्तेः अस्याः आशयं कथयामि, एकैकस्य पदस्य अर्थं च कथयामि, भवन्तः निश्चयेन अवगमनं कर्तुं शक्नुवन्ति। इतः आरभ्य अन्योन्याश्रयदोषस्य परिहारः आरब्धः वर्तते। इदानीं परिहारः कथं करिष्यते तस्य आरम्भः इतः अग्रे तत्र करिष्यते। समीचीनम्। आम्, कथयति एवञ्च, पुनः पङ्क्तौ आगच्छन्तु। एवञ्च हल् संज्ञाम् अनुपजीव्य एव, नाम हल् नाम कः इति अनुपजीव्य एव, नाम इति विषयम् अनाश्रित्य एव, अथवा इति विषयम् अनुक्त्वैव, नाम हल् कः इति स्पष्टतया न उक्तं वर्तते केन, सूत्रकारेण इति इत्यर्थः। अनुपजीव्य एव हल् सूत्रे, नाम हल् इति यत् चतुर्दशं सूत्रं वर्तते तस्मिन् सूत्रे लकारस्य केनचित् सूत्रेण इत् संज्ञाम् अबोधयित्वा, नाम अस्य इत् संज्ञा भवति, यदि तस्य इत् संज्ञां वा कथयेत् सूत्रकारः, ततः परं तत्र हल् पदार्थः ज्ञातः भविष्यति। यतः इत् संज्ञायां स्पष्टतायाम् आदिरन्त्येन सहेता हल् पदार्थस्य अथवा हल् इति प्रत्याहारस्य निर्माणाय सर्वात्मना सिद्धः भविष्यति, अथवा हल् पदार्थस्य निर्माणमेव करिष्यति। हलम् आदाय हलम् अस्माकं पुरतः आनीय स्थापयिष्यति। एषः हल् अस्ति, भो स्वीकरोतु, करोतु इदानीं हलन्त्यम् इत्यनेन सूत्रेण इत् संज्ञा हलाम्। समीचीनम्। अतः केनचन सूत्रेण इत् संज्ञाम् अबोधयित्वा, नाम इत् संज्ञा तु न बोधिता सूत्रकारेण। अग्रे कथयति हलन्त्यम् इति हलाम् इत् संज्ञा बोधनं, नाम हलन्त्यम् इत्यनेन सूत्रेण अयुण् इत्यत्र ण, रुल् इत्यत्र क, एवङ् इत्यत्र ङ, एतेषां हलाम् अन्तिमानां हलाम् इत् संज्ञा बोधनं यद् पाणिनिना आरब्धं वर्तते हलन्त्यम् इत्यनेन सूत्रेण, तत् पाणिनेः अयुक्तं,
नाम तथा न युज्यते। आदौ इत्संज्ञकः वर्णः हल् इति अन्तिमे सूत्रे यदि बोध्यते ततः आदिरन्तेन सहेता इत्यस्य प्रवृत्तिः भविष्यति खलु। अतः शास्त्रे अग्रे कार्यं भविष्यति, अन्योन्याश्रयसदृशः दोषः अपि उपस्थितः न भविष्यति खलु इति आशङ्क्य कथयति। हल् संज्ञाम् अनुपजीव्य एव, नाम हल् संज्ञाम् अनाश्रित्य एव अथवा हल् संज्ञां स्फुटतया अनुक्त्वैव हल् सूत्रे, नाम हल् इति प्रत्याहारसूत्रे लकारस्य इत् संज्ञां विधातुं सर्वमपि अन्योन्याश्रयदोषस्य परिहारः यदि हल् इति प्रत्याहारसूत्रे चतुर्दशे सूत्रे लकारस्य इत् संज्ञां यदि जानीयात् एषः एतद् आदिरन्तेन सहेता इति सूत्रं, तर्हि अनुक्षणमेव तत्र हल् इति पदार्थः, हल् इति प्रत्याहारः निर्मितः भविष्यति। ततः हलन्त्यम् इत्यस्य अर्थः ज्ञातः भविष्यति, अन्योन्याश्रयदोषः परिहृतः भविष्यति। अतः कथयति हल् सूत्रे लकारस्य इत् संज्ञां विधातुं, तर्हि तस्य इत् संज्ञा कर्तव्या खलु, कथञ्चित् तत्र कश्चन उपायः कर्तव्यः खलु। अतः विधातुं हलन्त्यम् इति सूत्रं, नाम हलन्त्यम् इति अष्टाध्याय्यां यत् सूत्रं पठितं वर्तते तत् सूत्रं द्विः आवृत्य, नाम तस्य आवृत्तिद्वयं करोति, वारद्वयं तत् सूत्रं पठति इति। प्रथमं सूत्रम् उपक्षिपति, नाम प्रथमं सूत्रम् अत्र तत्र तस्य उपक्षेपं करोति इति। प्रक्षेपं न उपक्षेपं करोति, प्रक्षेपोपक्षेपयोः मध्ये कश्चन भेदः। प्रक्षेपः तु तत्र ऋषेः अभिप्रायम् अथवा मूलकर्तुः अभिप्रायं तत्र अनुक्त्वा एव, अभिप्रायम् उल्लङ्घ्य तत्र अतिरिक्तस्य कस्यचित् ग्रन्थकर्तुः अभिप्रायविरुद्धस्य वचनस्य समावेशः प्रक्षेपः। उपक्षेपस्तु तत्र यदि शास्त्रे काचित् न्यूनता दृश्यमाना वर्तते तां न्यूनतां पूरयितुं तत्र कञ्चन वचनं यदि अतिरिक्ततया ग्रन्थकारेण वा अथवा व्याख्यात्रा वा तत्र निवेश्यते अथवा सः कस्यचित् वचनस्य निवेशं करोति, सः उपक्षेपः इति वक्तव्यः। यद्यपि प्रक्षेपाः दीक्षितेन बहवः कृताः वर्तन्ते, तेषां प्रक्षेपाणां विषये सद्यः चर्चा नास्ति, आगमिष्यति, सोऽपि समयः आगमिष्यति, तदा वयं बोधयन्तः गच्छामः। ते प्रक्षेपाः दोषवशात् वा कथञ्चित् वा सन्ति तु सन्ति, परन्तु प्रकृते प्रक्षेपः नास्ति, प्रकृते उपक्षेपः वर्तते। अस्तु, प्रकृते विषये एव सद्यः बुद्धिं कुर्मः। अन्योन्याश्रयः यः दोषः तस्य परिहारः अस्माभिः इदानीम् अग्रे कर्तव्यः वर्तते। स च परिहारः तदा भविष्यति यदा हलन्त्यम् इति सूत्रं वारद्वयं पठिष्यते। तत्र प्रथमतया यत् पठिष्यते सूत्रं तस्य अर्थविशेषः यदा करिष्यते ततः परमेव अन्योन्याश्रयदोषस्य परिहारः भविष्यति। अतः कथयति, किं कथयति व्याख्यातारं पश्यन्तु। प्रथमसूत्रम् उपक्षिपति हलन्त्यम् इति। तत्र दोषः कथं परिहृतः भविष्यति तं विषयम् अहम् उक्तवान् अस्मि, पुनरपि तं बुद्धौ स्थापयन्तु। तत् दोषपरिहारं बुद्धौ स्थापयन्तः अत्रत्यं विषयं शृणुमः यदा, तदा इतोपि विषयः दार्ढ्यं प्राप्स्यति। अस्तु, नाम हल् इति प्रत्याहारसूत्रे यदा लकारस्य इति संज्ञा करिष्यते ततः आदिरन्तेन सहेता हल् इति प्रत्याहारनिर्माणाय समर्थं भविष्यति सूत्रं, ततः अन्योन्याश्रयदोषोऽपि परिहृतः भविष्यति इति अस्ति अत्र विषयः। भवतु, व्याख्याग्रन्थक्रमानुसारं गच्छामः, इतोपि स्पष्टता भविष्यति। यत्र व्याख्यायामेव प्रौढत्वम् अथवा सम्भ्रमः अथवा क्लेशः अथवा दुरूहत्वं भविष्यति, तत्र अहं निश्चयेन भवतां मम सामर्थ्यानुसारं साहाय्यं करिष्यामि। भवतु नाम कथयति हलन्त्यं मूलं गच्छन्तु। यत्र कुत्रापि टीकायाम् एतानि स्थूलाक्षराणि आगमिष्यन्ति तत्र अवगन्तव्यं, मूले किञ्चन वचनम् आरब्धं वर्तते, तद् इङ्गितीकुर्वन्नस्ति व्याख्याता।
मूले गच्छन्तु किमुक्तं हलन्त्यम् अपि च ततः अपि पूर्वं काचित् सङ्ख्या दृश्यते भवद्भिः एका इति प्रथमा सङ्ख्या दृश्यते सङ्ख्यावचनत्वेन एकम् इति दृश्यमानं वर्तते तत्र नाम सूत्रात् पूर्वं यां सङ्ख्यां भवन्तः पश्यन्तः सन्ति सा सङ्ख्या कौमुदीसङ्ख्या सूत्रात् परं यां सङ्ख्यां भवन्तः पश्यन्तः सन्ति 1 त्रीणि त्रीणि सा सङ्ख्या अष्टाध्यायीस्थसङ्ख्या वर्तते अनयोः उभयविधसङ्ख्ययोः अपि सम्यक् परिचयः स्यात् यतः अग्रे तत्र एताः सङ्ख्याः आदाय विशिष्टानि कार्याणि अस्माभिः कर्तव्यानि वर्तन्ते यद्यपि तत्र प्राक्तनकौमुद्याः या सङ्ख्या वर्तते तस्याः सङ्ख्यायाः महत्त्वं नास्ति अष्टाध्याय्याः या सङ्ख्या वर्तते तस्याः सङ्ख्यायाः एव महत्त्वं वर्तते परन्तु तद्वयं कालक्रमेण तद्महत्त्वं वयम् अवगमिष्यामः अस्तु इदानीं प्रथमं सूत्रं यद् हलन्त्यमिति सूत्रस्य द्विः आवृत्तिः क्रियमाणा वर्तते कृता वर्तते इत्येव चिन्तयन्तु कुतः एतद् हलन्त्यमिति एकं सूत्रं तदनन्तरम् आदिरन्त्येन सहेता तदनन्तरं पुनः हलन्त्यं पठिष्यते अग्रे मूले एव अतः वारद्वयमिदं सूत्रं पठिष्यते तत्र प्रथमतया यत् सूत्रं पठितं वर्तते तस्य पदपरिचयः तस्य अर्थः तस्य प्रयोजनं तु सामान्येन श्रुतमपि वर्तते अन्योन्याश्रयदोषपरिहाराय एतस्य आवृत्तिः कृता वर्तते अतः तत्र प्रथमम् इदं सूत्रम् अन्योन्याश्रयदोषपरिहाराय भवति इति परन्तु ग्रन्थकारः तत्र बोधयन् अस्ति नाम आवृत्तस्य अस्य प्रथमस्य सूत्रस्य अर्थं बोधयन् अस्ति किं कथयति पश्यन्तु एकपदं सूत्रम् आदौ एव स्पष्टीकरणं कुर्वन् अस्ति इदं सूत्रम् एकपदं वर्तते अस्मिन् एकमेव पदं वर्तते आम् यद्वितीयं हलन्त्यमिति सूत्रं वर्तते तत्र पदच्छेदः कथं तत्तु सर्वं तत्रैव द्रक्ष्यामः वयम् अत्र आगच्छन्तु अपि च किमर्थम् इदं सूत्रम् आवृत्तं वर्तते तत्प्रयोजनं बुद्धेः मापसरतु इति तत्र नापसरतु इति तत्र किञ्चित् अवधानं कुर्वन्तु अतः विचारस्य स्पष्टता भविष्यति अस्तु एकपदं सूत्रम् अस्मिन् सूत्रे एकमेव पदम् अस्ति कथयति हलि अन्त्यं हलन्त्यम् इति तस्य विग्रहः हलि अन्त्यं हलन्त्यं यथा शास्त्रे विद्वान् शास्त्रविद्वान् इति कथयामः खलु तत्र शास्त्रे इति सप्तमी विभक्तिः भवति समासे तत्र सप्तमी न श्रूयते अतः अत्रापि एकमेव पदं वर्तते तस्य विग्रहः एवं क्रियते हलि अन्त्यं हलन्त्यं मेलनं यदा भवति तदा हलि इत्यत्र या सप्तमी श्रूयमाणा वर्तते तस्याः लोपः भवति अन्त्यम् इत्यत्र यः प्रत्ययः श्रूयमाणः वर्तते सु इति यस्य स्थाने इति श्रूयते तस्यापि लोपः भवति मेलनेन हल् अन्त्य अनयोः एव सम्मेलनं भवति ततः परं पुनः प्रत्ययोत्पत्तिः भवति सुस्थाने भवति पूर्वरूपादिकं भवति हलन्त्यम् इति रूपं सिद्ध्यति समीचीनं तर्हि पदच्छेदः उक्तः अग्रे कथयति नाम अत्र समासविचारः क्रियमाणः वर्तते यैः समासः पूर्वं सामान्येन वा पठिताः ते अवगन्तुं शक्नुवन्ति यैः न पठिताः वर्तन्ते ते शृण्वन्तु विशेषेण स्पष्टता तु समासप्रकरणे भविष्यति नाम हलि अन्त्यम् इत्यत्र समासः कथं कृतः भोः इति कथयति शौण्डादेः आकृतिगणत्वात् सप्तमी शौण्डैः इति सप्तमी समासः नाम शौण्डादि नाम सप्तम्यन्तं यत् पदं वर्तते तस्य सप्तम्यन्तस्य पदस्य तत्र शौण्डादिगणे पठितैः शब्दैः सह एव समासः भवति पाणिनिना गणपाठः अपि खलु लिखितः वर्तते अग्रे वयं तस्य अपि परिचयं प्राप्स्यामः अतः शौण्डादिगणः अपि एकः कश्चन पाणिनिना पाठः कृतः गणः निर्मितः वर्तते तस्मिन् गणे केचन शब्दाः पाणिनिना पठिताः वर्तन्ते अतः सः गणः आकृतिगणः वर्तते आकृतिगणविषये चर्चा यद्यपि अग्रे भविष्यति तथापि अत्र कथयामि चेत् आकृतिगणत्वं नाम यस्मिन् गणे शब्दानां काचित् निश्चिता सङ्ख्या न भवति तदाकृति नाम यथा शब्दाः तत्र पठिताः वर्तन्ते तेषां शब्दानाम् आकृतितुल्याः अन्येपि शब्दाः यदि केचन सन्ति प्रयोगं दृष्ट्वा तादृशानाम् अन्येषाम् अपि शब्दानां वयं तत्तद्गणे अन्तर्भावं कर्तुं शक्नुमः
इति। अतः प्रकृते शौण्डादिगणे तत्र अन्त्यशब्दस्य अपि अन्तर्भावः क्रियते। अतः तत्र हलि अन्त्य, हलि इति सप्तम्यन्तस्य अन्त्य इत्यनेन सह समासः भवितुम् अर्हति। अतः हलन्त्यम् इति रूपं साध्यते इति सूत्रं इति एकपदात्मकं यत् पदं वर्तते तत्र समासः साध्यते इत्यर्थः। अतः कथयति इति सप्तमी समासः। सप्तमी समासः इति तत्पुरुषसमासस्य कश्चन भेदः वर्तते। अपरं नाम अस्य सप्तमी तत्पुरुषसमासः इत्यपि वर्तते। तच्च वयं विस्तरेण समासप्रकरणे पठिष्यामः। अग्रे कथयति सुप्सुपा इति समासो वा। सुप्सुपा समासः नाम केवलसमासः, यथा पूर्वं भूतः भूतपूर्वः, नाम यस्य नामविशेषः न भवति तादृशः समासः अपि अत्र वक्तुं शक्यते। तस्मिन् विषये अपि वयं समासप्रकरणे पठिष्यामः इति। समीचीनम्। अग्रे कथयति हलपदमिह सूत्रपरं, नाम हलि अन्त्यम् इत्यत्र हलन्त्यम् इत्यत्र हल् इति यत् श्रूयमाणं वर्तते तद् प्रत्याहारसूत्रेषु अन्तिमं 14 सूत्रं वर्तते। समीचीनम्। एतावन्तं विचारम् एव अद्य वयं पठिष्यामः। अतः अद्य वयं तत्र अन्योन्याश्रयः कयोः सूत्रयोः मध्ये प्रवृत्तः वर्तते तं विषयं बुद्धौ स्थापयामः दार्ढ्येन। सः कथं दोषः भवति इति विषयं बुद्धौ स्थापयामः। तस्य च परिहाराय अयम् आरम्भः यः क्रियमाणः वर्तते तस्य आरम्भं च वयं बुद्धौ स्थापयामः। इतोपि अग्रे परिहारस्तु एतावता न जातः वर्तते। परिहारविषयः वयं अस्माभिः अग्रिमे पाठे पठिष्यते। अद्य तावत् अयं पाठः अत्रैव उपसंह्रियते। अतः अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इत्येवञ्च संज्ञाप्रकरणस्य पञ्चमः एषः पाठः अद्य समाप्तिं गतः। अग्रिमः पाठः षष्ठः पाठः भविष्यति। नमः सर्वेभ्यः श्रोतृभ्यः।